శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిः దసాధనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామభిత్రయవతు. గణేశాయ నమః, సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి భద్రం కర్ణేభిః శృణుయామ దేవాః, భద్రం పశ్యేమాక్షభిర్యజత్రాః, స్థిరైరంగైః స్తుష్టువాగుంసస్తనూభిः వ్యశేమ దేవహితం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాః, స్వస్తి నః పూషా విశ్వవేదాః, స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిః, స్వస్తి నో బృహస్పతిర్దధాతు. ఓం శాంతి శాంతి శాంతి. నమస్తే గణపతయే. త్వమేవ ప్రత్యక్షం తత్వమసి, త్వమేవ కేవలం కర్తాసి, త్వమేవ కేవలం ధర్తాసి, త్వమేవ కేవలం హర్తాసి, త్వమేవ సర్వం కల్విదం బ్రహ్మాసి. త్వం సాక్షాద్ ఆత్మాసి నిత్యం. ఋతం వచ్మి సత్యం వచ్మి. అవత్వం మాం అవవక్తారం అవశ్రోతారం అవదాతారం అవధాతారం అవానోచానమవశిష్యం అవపశ్చాతాత్ అవపురస్తాత్ అవోత్తరతాత్ అవదక్షిణాతాత్ అవచోర్ధ్వాతాత్ అవాధరతాత్. సర్వతో మాం పాహి పాహి సమంతాత్. త్వం వాङ्మయస్త్వం చిన్మయః, త్వమానందమయస్త్వం బ్రహ్మమయః, త్వం సచ్చిదానందాద్వితీయోసి, త్వం ప్రత్యక్షం బ్రహ్మాసి, త్వం జ్ఞానమయో విజ్ఞానమయోసి. సర్వం జగదిదం తత్తో జాయతే, సర్వం జగదిదం తత్తస్థిష్టతి, సర్వం జగదిదం త్వయిలయమేష్యతే, సర్వం జగదిదం త్వయి ప్రఖ్యేతి. త్వం భూమిరాపో నలో నిలో నభః, త్వం చత్వారి పదాని, త్వం గుణత్రయాతీతః, త్వం అవస్థాత్రయాతీతః, త్వం దేహత్రయాతీతః, త్వం కాలత్రయాతీతః, త్వం మూలాధారస్థితోऽసి నిత్యం, త్వం శక్తిత్రయాత్మకః, త్వాం యోగినో ధ్యాయంతి నిత్యం. త్వం బ్రహ్మాస్త్వం విష్ణుస్త్వం రుద్రస్త్వం ఇంద్రస్త్వం అగ్నిస్త్వం వాయుస్త్వం సూర్యస్త్వం చంద్రమాస్త్వం బ్రహ్మ భూర్భువస్సువరో గణాదీం భూర్భువచ్చార్య వర్ణాదీం స్తదనంతరం అనుస్వారః పరతరః అర్ధేందులసితం ఆరేణ రుద్ధం ఏతత్వమనుస్వరూపం అకారః పూర్వరూపం అకారో మధ్యమరూపం అనుస్వారశ్చాంత్యరూపం బిందురుత్తరరూపం నాదస్సంధానం స్వగంహితా సంధిః సైషా గణేశ విద్యా గణకరిషి నిశ్రుత్ గాయత్రై ఛందః గణపతిర్దేవతా. ఓం గం గణపతయే నమః. ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్.
एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तपाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं तु सृष्ट्याधो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां परः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः आमदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो धघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्र प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे स्वर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् वज्रणहाय विद्महे तीक्ष्णदग्रष्णाय धीमहि तन्नो नारसिंह प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्नि प्रचोदयात् महादेवी च विद्महे विष्णुपत्नीश्च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् साईरामाय विद्महे आत्मा रामाय धीमहि तन्नो बाबा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात्
सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान् नित्यम् विश्वम् नारायणकम् हरिम् विश्वमेवेदम् पुरुषत्वद्विष्णुपदेवते अधिम् विश्वस्यात्मेश्वरकम् शाश्वतकम् शिवमच्युतम् नारायणम् महात्मेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मतत्त्वम् नारायणः परः नारायणपरो ध्याताध्यानम् नारायणः परः यस्य किञ्चित् जगत् सर्वम् दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगम् समुद्धयन्तम् विश्वशम्भुवम् पद्मघोषप्रदेहासिकम् हृदयम् चाप्यथामहम् अधो निश्चाविधस्यान्तेनाभ्यामुपरितिष्ठते कालमालाकुलम् भाति विश्वस्यायतनम् महते सन्ततगुम् शिलाभिस्तुलम् मत्याघोषसन्निभम् तस्यान्ते सुचिरगुम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः सोऽघ्रभग्भुवजम् तिष्ठन्नाहारमतिरः कविः श्रियगोर्धमदस्यायीरश्मयस्य सुदन्तता सन्धावयति स्वम् देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणियोर्ध्वाभिवस्थितः नीलतोयतमध्यस्ताविद्युल्लेखे भवास्वरः देवारशोकवत्तन्मे भेदाभास्वत्यणोपमा तस्याः शिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिव स हरिः सेन्द्र सोऽक्षरः परमेश्वरान् हृदगम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् जातवेदसे सुनभामसो ममराधिहतो निदहाधिवेदः सनः परिषदि दुर्गानि विश्वानावे वसुन्धुम् दुरिताधिग्ने तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफले दुष्टाम् दुर्गाम् देवीहुम् शरणमहम् प्रपद्ये सुतरतरसे नमः अग्ने त्वम् पारयानभ्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा ओश्च पृथिवी बहुलान उर्वी भवातोकायतनया यशीयो विश्वाणि नो दुर्गः जातवेदः सिन्धुन्ननावादुरितादिवर्षी अग्ने त्रिवन्मनसा गृणाणोऽस्माकम् बोध्यमिता धनूनाम् ऋतराजितुम् सहमानमुग्रमग्निकुम्भुवेम परमात्सतस्थात् स नः परिषति दुर्गानि विश्वाशामद्देवोऽधिदुरिताध्यग्ने रत्नोऽशिगमेढ्योत्वरे सनात्सहोधानव्यसदस्ये स्वांशाग्नेर्धनम् विप्रयस्वास्मभ्यम् ततो भगमायिदस्म गोभिर्दुष्टमहिजोनिषिक्तम् तवेन्द्रविष्णोरणसञ्चरेव नाकस्य पृष्ठमपि सम्पदा नो वैष्णवीम् लोकयमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात् मेधा देवी जुषमाणानाघात् दृष्ट्वाधि भद्रा सुमनस्य माना त्वया जुष्टानुदमाना दुरुक्तान् बृहत्पदेव विदते सुवीराः त्वया दुष्टरशर्भवति देवि त्वया ब्रह्मा गतश्रीरुदत्वया त्वया दुष्टश्चित्रम् विन्दते वसुतानो जुषत्पत्रविणो न मेधे मेधाम् इन्द्रो ददातु मेधाम् देवी सरस्वती मेधाम् मे अश्विना भुवावागत्ताम् पुष्करस्रजा अप्सरासु मेधा गन्धर्वेषु जन्मनः दैवी मेधा सरस्वती सा माम् मेधासुरभिर्जुषतागुस्वाहा आमाम् मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगदीशगम्याम् ऊर्जस्वती वयसा बिन्वमाना सा माम् मेधासु प्रतीकाजुषन्ताम् मयि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो ददातु मयि मेधाम् मयि प्रजाम् मयेन्द्र इन्द्रियम् ददातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो भ्राजो ददातु हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसु हरेण नागम् निहितम् गुहायाम् विप्राजते तदयो विशन्ति
वेदांत विज्ञान सुनिश्चितार्थ संन्यास योगाद्यतय शुद्ध सत्त्वाः ते ब्रह्मलोके दुपरांत काले परामृतात् परिमुच्यन्ते सर्वे दह्रम् विभापम् परमेश्वभूतम् यत्पुण्डरीकम् पुरमध्यसग्रस्तम् तत्रापि दग्रम् गगनम् विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्य महेश्वरः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवौतो धैषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या दैषशिवतमा शिवम् बभूव ते तनुः शिवाशरव्यायातपदयानो रुद्रमृळय या ते रुद्रशिवा तनूरघोरा पापकाशिनी दयानस्तनुभासन्तमया गिरिशन्ताभिजागशी या विशुम् गिरिशन्तहस्ते विवर्षस्तभ शिवाम् गिरिध्रताम् रुर्महिगुंसे पुरुषम् जगत् शिवेण वचसा त्वा गिरिशाच्छावतामसि यथा न सर्वमिज्जगत् यक्ष्मगुम् सुमना असत् अध्यवोचति भक्ता प्रथमो देव्योऽभिषगे अहीगुश्च सर्वान् जम्पयन् सर्वाच्चयातु धान्यः असौ व्यस्ताम्रो अरुणोद भभ्रस्सु मङ्गलः हे क्षेमागुम् रुद्रा अभितो दिक्षु श्रुता सहस्रसो वैशागुम् नीलयीमहे असौ व्योमदर्पनिलीलग्रीवोऽभिलोहितः उदैनम् गोपादृशन्न दृशन्नदहार्यः उदैनम् विश्वाभूतानि दृष्टो मृळयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्त्वारोऽहम् देभ्यो करन्नमः रमुञ्चतन्वनस्तमयोराग्नियोर्जाम् यास्त देहस्तैषभपराथा भगवो मम अवदत्यतनुस्वघुम् सहस्राक्षशतेषु ते निशीरिशल्याणाम् मुखा शिवो नः सुमना भव विच्छिन्दनर्कवर्धिनो विशल्यो बाणवागुम् हुत अनेसन्नस्तेषु महापुरुष्य निषङ्गते या ते धर्मे दुष्टमहस्ते बभूव ते तनुः तयास्मान् विश्वधस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय न तदाय धृष्णवे भवाभ्यामुदते नमो बाहुभ्याम् तपदन्वने परिधेदन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुतिस्तभारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कोल्याय च नमः आर्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः शस्याय च भैन्याय च नमः सिगत्याय च प्रभाष्याय च ॐ त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकविवन्दनान् मृत्योर्मुक्षीयमामृतात् सञ्च मे मयश्च मे प्रियम् च मे नुगामश्च मे कामश्च मे सोमनसश्च मे भद्रम् च मे श्रेयश्च मे वत्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे धर्ता च मे त्रयमश्च मे धृतश्च मे विष्णुम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे दोश्च मे प्रसोश्च मे श्रीरम् च मे लयश्च मरुतम् च मे अमृतम् च मे यक्ष्मम् च मे नामयश्च मे जीवादुश्च मे दीर्घायुध्वम् च मे नमित्रम् च मे भयम् च मे सुगम् च मे शयनम् च मे भूषा च मे सुधिनम् च मे
योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वावां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तवन्नपामायतनम् आयतनवान् भवति यो मुष्यतपदायतनं वेद आयतनवान् भवति आपो वा अमुष्यतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संजन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसय्यधायिने नमो भयं वै श्रवणाय कुर्महे सभे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः भ्रष्टं मात्राहीनं प्रियभवेत् तत्सर्वं यथा देव नारायणमोस्तुते वर्गबन्धुमात्राणि सर्वाणाक्षराणि च योरायातिरिक्तानि सहस्रसायीश्वरः अपराधसहस्राणि ह्रियन्ते हर्निशम्मयः दासोऽयमिति मामत्वा समत्पदायीश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम समाकारुण्यभावेन रक्षरक्षसायीश्वरः हरिः ओम् तत्सत् श्री साईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः जय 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 हे गजानना जय जय हे गजानना जय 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 हे गजानना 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 हे गजानना हे गजानना
जय साई भवानी जय साई भवानी साईश्वरी अम्ब जगदीश्वरी साईश्वरी अम्ब जगदीश्वरी साईश्वरी अम्ब जगदीश्वरी साईश्वरी अम्ब जगदीश्वरी
साई जननी मा देवी माँ जय जय वैष्णव देवी माँ जय वैष्णव देवी माँ जय जय वैष्णव देवी माँ जय वैष्णव देवी माँ जय जय वैष्णव देवी माँ जय जय वैष्णव देवी माँ जय
आई त्रिशूलधारिणी संतोषी माँ जय जय साई माँ अम्ब मंदहासवदनी मनोहरि साई जगज्जननी मंदहासवदनी मनोहरि साई जगज्जननी अम्ब मंदहासवदनी मनोहरि साई जगज्जननी अम्ब मंदहासवदनी मनोहरि साई जगज्जननी माता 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 जगज्जननी माता माता जगज्जननी मंदहासवदनी मनोहरि साई जगज्जननी मंदहासवदनी मनोहरि साई जगज्जननी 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 शुभकरी साई जगन्माता सत्य साई जगन्माता सत्य साई जगन्माता सत्य साई जगन्माता सत्य साई जगन्माता अम्ब मंदहासवदनी मनोहरि साई जगज्जननी शेर सवारी जोता वाली अम्बे भवानी माँ शेर सवारी जोता वाली अम्बे भवानी माँ सवारी जोता वाली अम्बे भवानी माँ शेर सवारी जोता वाली अम्बे भवानी माँ दर्शन दे दो माँ दर्शन दे दो माँ अब तो दर्शन दे दो माँ तेरे सारे जो भी आए जाए कभी न खाली तेरे द्वारे जो भी आए जाए कभी न खाली तू अम्बे त्रिशूलधारिणी भक्तों की रखवाली तू त्रिशूलधारिणी भक्तों की रखवाली माँ जय जयकार करे माँ तेरे लाखों लाख जय
स्वरूपिणी जननी मा राजराजेश्वरी जगदीश्वरी राजराजेश्वरी जगदीश्वरी राजराजेश्वरी जगदीश्वरी राजराजेश्वरी जगदीश्वरी रंबे मंगलकारिणी रंबे मंगलकारिणी राजराजेश्वरी जगदीश्वरी जगदम्बे मंगलकारिणी राजराजेश्वरी जगदीश्वरी राजराजेश्वरी जगदीश्वरी जगदोधारिणी भक्तिविहारिणी जगदोधारिणी भक्तिविहारिणी सुखदायिनी साई जननी सुखदायिनी साई जननी सुखदायिनी साई जननी सुखदायिनी साई जननी राजराजेश्वरी जगदीश्वरी मंगलमय वरदे भवानी मंगलमय वरदे भवानी माता महेश्वरी दुर्गा भवानी मंगलमय वरदे भवानी अजर अमर परब्रह्म स्वरूपिणी
सुखदवाये मंगल वरदे भवानी अजर अमर बर ब्रह्म स्वरूपिणी निराकार तू हे जगजननी हे जगजननी हे जगजननी हे जगजननी हे जगजननी दुर्गे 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 जय जय मां दुर्गे दुर्गे जय जय मां दुर्गे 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 जय जय मां करुणासागरी मां करुणासागरी मां लिखपालिनी मां लिखपालिनी मां गदोधारिणी मां गदोधारिणी मां आई जय जय मां आई जय जय मां आई जय जय मां आई जय जय मां दुर्गे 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 जय जय मां दुर्गे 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 जय जय मां दुर्गे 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 जय जय हे अखिलांडेश्वरी मां हे अखिलांडेश्वरी मां हे अखिलांडेश्वरी मां हे अखिलांडेश्वरी मां अनाथ रक्षकी मां रक्षकी मां चामुंडेश्वरी करुणा
समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।